मीनाक्षरसमां दर्शयितुं तत्र विभक्ति भवति। स्वस्वामि भावादि संबंधं दर्शयितुं विभक्ति भवति। कर्म प्रवचनीय विभक्ति भवति। कर्म प्रवचनीय इति एक विशिष्टं तत्र अस्ति विशेषसंज्ञा। तद्वयं यदा द्वितीय विभक्तेः प्रकरणं यदा आरभते तथा वयं तस्मिन् विषये पठामः। एवं कर्म प्रवचनीयः इति। एवं पञ्च विषयान् आधारीकृत्य विभक्तयः भवन्ति इति एतावत्पर्यन्तं वयं ह्यः दृष्टवन्तः। ततः अग्रे वयं किञ्चित् आरब्धवन्तः प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इति। ततः वयम् आरम्भम् अल्पं स्वल्पप्रमाणेन कृतवन्तः। तत्र वयं पश्यामः अथ कारकप्रकरणं प्रथमा विभक्ति। विभक्तीनाम् आधारेण अत्र कारकाणां विवरणं भवति। विभक्ति तत्र मुख्यतः तत्र विभक्तीनामेव प्रथमादि सप्तम्यन्त विभक्तीनाम् अर्थविशेषव्यवस्थां दर्शयति अत्र। तदेव अत्र यदा मनोरमायां भवन्तः द्रष्टुं शक्नुवन्ति। पश्यतु तत्र प्रथमादि सप्तम्यन्त सप्तविभक्तीनाम् अर्थविशेषव्यवस्थान् दर्शयितुम् उपक्रमते। तेन कारणेन विभक्ति आधारेण गच्छति कारकं। तत्र अन्यथा कारकाणां क्रमः भिन्नः अस्ति। तत्र ध्रुवोपाये अपादानम् इति अस्मिन् प्रकरणे कारके तु प्रथमं सूत्रं भवति। परन्तु अत्र तु विभक्तीनाम् आधारेण तत्र विभक्ति दृष्ट्या तत्र क्रमः कृतः अस्ति वैयाकरणसिद्धान्तकौमुद्यां। तेन अत्र प्रथमं सूत्रं तत्र किं भवति? प्रातिपदिकार्थ लिङ्ग परिमाणवचनमात्रे प्रथमा इति तत्र अस्ति। तत्र पश्यामः वयं मात्रे इति शब्दः अस्ति। मात्रे इति शब्दः वस्तुतः एतस्य प्रातिपदिकार्थश्च लिङ्गं च परिमाणं च वचनं च इति प्रातिपदिकार्थलिङ्गपरिमाणवचनानि इति तस्य किं तस्य समासः। एवं समासः भवति इति द्वन्द्वसमासः भवति। प्रातिपदिकार्थं च तत्र लिङ्गं च परिमाणं च अनन्तरं वचनं च इति तत्र किं भवति? लिङ्गपरिमाणवचनमात्रे इति मात्रा शब्दस्य प्रत्येकं योगः। तत्र मात्रे इति शब्दः अस्ति। तत्र वयं ह्यः दर्शितवान्। यदा वयम् अत्र पश्यामः अयं शब्दः पश्यतु, सप्तमी एकवचनं मात्र इति शब्दः। तत्र द्वन्द्वान्ते श्रूयमाणः शब्दः प्रत्येकं युज्यते इति अस्ति। तत्र द्वन्द्वसमासे
एवमस्ति अन्ते यः शब्दः भवति अत्र मात्रशब्दः अस्ति तद् किं भवति तद् सर्वेभ्यः शब्देभ्यः सः अन्वयः तस्य भवति सम्बन्धः भवति तेन कारणेन मात्रशब्दस्य द्वन्द्वान्ते श्रूयमाणः शब्दः प्रत्येकम् अभिसम्बध्यते इति अस्ति नियमः तदाधारेण यदा विवरणं वयं कुर्मः तर्हि प्रातिपदिकार्थे इति एकम् अस्ति लिङ्ग प्रातिपदिकार्थमात्रे इति भवति लिङ्गमात्रे परिमाणमात्रे वचनमात्रे इति तत्र अन्वयः भवति अथवा विश्लेषणं भवति प्रातिपदिकार्थमात्रे लिङ्गमात्रे अनन्तरं परिमाणमात्रे वचनमात्रे च प्रथमा स्यात् इति तस्य सामान्यतः तस्य अर्थः तत्र इदानीं पुनः एकैकस्य शब्दस्य वस्तुतः तत्र किञ्चित् विश्लेषणम् अस्माभिः करणीयं भवति प्रातिपदिकार्थः नाम प्रातिपदिकम् इति शब्दः अस्ति प्रातिपदिकस्य अर्थः प्रातिपदिकार्थः प्रातिपदिकं नाम किमस्ति इति किञ्चित् एकवारं द्रष्टव्यं तत्र प्रातिपदिकार्थः इत्यस्य कश्चन अर्थः तत्र दत्तः अस्ति तत्र किं मनोरमायां तत्र अस्ति यस्मिन् प्रातिपदिके उच्चारिते यस्य अर्थस्य नियमेन उपस्थितिः भवति सः तदर्थः इति प्रातिपदिकार्थः इति मनोरमायाम् अस्ति भवन्तः द्रष्टुं शक्नुवन्ति तद् एतद् इदानीं मया नियता उपस्थितिः वदामि यस्मिन् प्रातिपदिके उच्चारिते यस्य अर्थस्य नियमेन उपस्थितिः भवति सः तदर्थः इति अस्ति तत्र एवमस्ति प्रातिपदिकार्थः इत्यस्य सामान्य विवरणम् अत्र अस्ति परन्तु प्रातिपदिकम् इत्यपि ज्ञातव्यमस्ति अस्माभिः प्रातिपदिकं नाम किमस्ति तत्र प्रातिपदिकम् इत्यस्य दृष्टिद्वयम् अर्थात् वयम् एवं सूत्ररीत्या अपि तस्य विवरणं कर्तुं शक्यते सामान्यतः लौकिकप्रयोगानुसारमपि तत्र तस्य विवरणं कर्तुं शक्नुमः तस्य एवमस्ति भवन्तः पश्यन्तु इदानीं एकं सामान्यं पश्यामः वयम् इदानीम् एकसिद्धरूपं पश्यामः यदा वयम् अत्र पश्यामः रामः अनन्तरं रामौ अनन्तरं रामाः इति भवन्तु इति तत्र एवमस्ति अन्य विभक्तयः अपि एवमेवं भवन्ति तत्र रामम् इति भवति अथवा रामौ इति भवति रामान् इति भवति एतत् सर्वं भवन्तः जानन्ति सिद्धरूपं जानन्ति पश्यतु अत्र सर्वत्र एकं वैशिष्ट्यं नाम मूलतः प्रकृति किमस्ति राम इति अस्ति तेन सह भिन्न प्रत्ययाः भवन्ति कुत्रचित् सुप्रत्ययः भवति अथवा कुत्रचित् औ प्रत्ययः भवति कुत्रचित् जस् प्रत्ययः भवति एवं परिवर्तनं भवति तर्हि मूलतः राम इति तद् प्रतिपदे तदस्ति प्रतिपदं तद्भवति प्रतिपदं भवति इति कृत्वा वयं किं वक्तुं शक्नुमः प्रातिपदिकम् इति वक्तुं शक्नुमः कारणम् एकसिद्धरूपं वयं पश्यामः सप्तविभक्तिषु अपि यत् कामन् अस्ति सामान्यमस्ति सर्वसाधारणमस्ति तत् प्रतिपदं तदस्ति तेन कारणेन तत् प्रतिपदं तद् अस्ति केवलं तत् प्रकृति इत्युच्यते एषः भागः प्रकृति इत्युच्यते प्रकृति इति वदतु अन्यथा वयं किं वद प्रकृति इति एकनाम अन्यथा प्रातिपदिकम् इति लौकिकव्यवहारे प्रकृति अनन्तरं प्रत्ययः मिलित्वा तत्र पदं भवति प्रकृति प्रत्यय मिलित्वा पदं भवति इति अस्ति तत्र इदानीं पुनः अत्रैव आगच्छामः तत्र यस्मिन् इदानीं प्रातिपदिकस्य द्वितीयः विषयः अस्ति यदा शास्त्रीयपद्धत्यापि प्रातिपदिकस्य विवरणं तु दत्तमस्ति तत् किमस्ति शास्त्रीयपद्धत्या विवरणं नाम तत्र किमस्ति व्याकरणसूत्रमस्ति अजन्तपुल्लिङ्गप्रकरणस्य प्रथमं सूत्रमस्ति अर्थवदधातुरप्रत्ययप्रातिपदिकम् इति अस्ति तत्र अर्थवदधातुरप्रत्ययप्रातिपदिकम् इति तत्र सूत्रमस्ति भवन्तः एतत् द्रष्टुं शक्नुवन्ति
इदानीं भवतां पुरतः यदा अनन्तरं पश्यतु अत्र अर्थ एतत् प्रातिपदिकम् इत्यस्य अपरं यदां शास्त्रीयं विवरणमस्ति पश्यतु अर्थवदधातुर् अप्रत्ययः प्रातिपदिकम् इति अस्ति एतत् प्रातिपदिकस्य प्रातिपदिकसंज्ञा यदा व्याकरणशास्त्रे विशेषसंज्ञा पारिभाषिकशब्दः एषः प्रातिपदिकमिति पूर्वं मया यत् प्रतिपादितं तत् पारिभाषिकशब्दः इति नास्ति एक किं वदामः यौगिकः शब्दः यौगिकार्थः अर्थात् एवमेव प्रतिपदं भवति इति कृत्वा तत् प्रातिपदिकम् इति उच्यते तर्हि अत्र पश्यामः चेत् संज्ञासूत्रे अस्ति यः अर्थवान् शब्दः धातुसंज्ञकः प्रत्ययसंज्ञकः प्रत्ययान्तः च नास्ति तस्य प्रातिपदिकम् इति संज्ञा भवति तर्हि इत्युक्ते यः धातुसंज्ञकः नास्ति भुवादयः धातवः इति धातुभिन्नानां तत्र प्रत्ययान्तभिन्नानाम् अनन्तरं पुनः अर्थवतां शब्दानाम् अनेन सूत्रेण प्रातिपदिकसंज्ञा विधीयते इति अर्थात् यः धातुः नास्ति यः प्रत्ययः नास्ति यः प्रत्ययान्तः नास्ति तदनन्तरं प्रत्ययान्तशब्दः अपि प्रातिपदिकम् इति अत्र न उच्यते तर्हि अत्र अनन्तरं विशेषविधिः भवति इतोपि एक नियमः अस्ति तर्हि धातुसंज्ञकः प्रत्ययसंज्ञकः प्रत्ययान्तः च नास्ति तस्य प्रातिपदिकम् इति संज्ञा भवति यथा राम कृष्ण अथवा यत्किमपि मूलप्रकृतिः भवति शब्दस्य यदा प्रत्यययोजनात् पूर्वं यः भागः भवति यदा शब्दनिष्पत्तिः इति वयं कथयामः यदा उणादिसूत्रैः वा अथवा केनापि प्रकारेण तत्र शब्दानां निष्पत्तिः भवति मूलरूपम् इत्यर्थः प्रकृति इत्युच्यते अथवा मूलरूपं यदा रामः इत्यत्र राम इति भागः प्रातिपदिकं भवति कृष्णः इत्यत्र कृष्ण इति भागः प्रातिपदिकं भवति कारणं सः धातुः नास्ति सः प्रत्ययः नास्ति सः प्रत्ययान्तः शब्दः अपि नास्ति तेन कारणेन तत् प्रातिपदिकम् इति तस्य तत्र एवं एकैकस्यापि विवरणमपि तत्र अस्ति पश्यतु धातुः इति भवन्तः जानन्ति भुवादयो धातवः तेषां प्रातिपदिकसंज्ञा नास्ति ते धातुसंज्ञा अस्ति तेषां भुवादयो धातवः इति तद्विहाय तदनन्तरं तत्र एवमस्ति धातुपाठे उपस्थिताः क्रियावाचिनः शब्दाः तथा सनाद्यन्ताः धातवः इति सूत्रेण सनादिप्रत्ययान्ताः धातवः भवन्ति एतादृशाः शब्दाः यद्यपि अर्थवन्तः सन्ति तथापि तेषां प्रातिपदिकसंज्ञा न भवति अर्थवत्वमस्ति किमर्थं विशेषतया तत्र धातूनाम् अर्थवत्वमस्ति परन्तु अर्थवत्वं यस्य यस्य अस्ति तत् सर्वं प्रातिपदिकं नास्ति तत् ज्ञातव्यं सर्वं प्रातिपदिकम् अर्थवत् प्रातिपदिकम् इति नास्ति अर्थवत् अधातुर अप्रत्यय प्रातिपदिकम् इति नियमः अस्ति अर्थवत् भवेत् परन्तु धातु न भवेत् प्रत्ययः न भवेत् प्रत्ययान्तश्च न भवेत् इति तत्र अनन्तरं पश्यतु प्रत्ययः प्रत्ययान्तः शब्दः रामः इति सुप्रत्ययान्तशब्दः प्रातिपदिकसंज्ञकः नास्ति यदि एकवारं प्रत्ययः भवति एकवारं प्रत्ययः युज्यते तस्य प्रातिपदिकत्वं पुनः नास्ति कुत्रचित् भवति तद्विशेषसूत्रेण तद्विधीयते यदा पूर्णतः नास्ति यदा अग्रिमसूत्रमस्ति कृत्तद्धितसमासाश्च इति सूत्रमस्ति तत्र प्रत्ययान्तशब्दानां विशेषविधिः अस्ति प्रातिपदिकसंज्ञा कारणम् अत्र स्पष्टमुक्तं यदि एकेन प्रातिपदिकेन सह कश्चन प्रत्ययः भवति तर्हि तस्य किं न भवति प्रातिपदिकत्वं न भवति तत् प्रातिपदिकं नास्ति प्रत्ययः नाम यदा सुप्रत्ययः इत्यादि प्रत्ययाः औ प्रत्ययः जस् प्रत्ययः अथवा अन्य प्रत्ययाः भवन्ति बहवः कृत् प्रत्ययाः भवन्तु तद्धित प्रत्ययाः भवन्तु अथवा अन्य भिन्न प्रत्ययाः एतेषामपि अर्थवत्वम् अस्ति प्रत्ययानाम् अर्थवत्वम् अस्ति प्रत्ययाः अपि अर्थं बोधयति तथा यदा रामः इति वयं कथयामः तत्र सु इति प्रत्ययः अस्ति राम प्लस् सु रामः तर्हि रामः इत्यत्र सुप्रत्ययस्य तद् एकवचनत्वं दर्शयति सत्यं खलु रामः इति प्रत्ययः एकवचनत्वं दर्शयति अर्थः तु अस्ति एव अर्थः अस्ति अर्थवदस्ति परन्तु प्रत्ययः अस्ति अर्थवदस्ति प्रत्ययः अस्ति प्रत्ययस्य प्रातिपदिकसंज्ञा नास्ति तर्हि धातोः किं नास्ति प्रातिपदिकसंज्ञा नास्ति प्रत्ययस्य केवलप्रत्ययस्य प्रातिपदिकसंज्ञा नास्ति प्रत्ययान्तस्य शब्दस्यापि प्रातिपदिकसंज्ञा नास्ति तत् त्रयमपि विहाय अर्थवत्
शब्दस्वरूपं प्रातिपदिकसंज्ञं स्यात् इति पारिभाषिकं विवरणं पाणिनेः। तत्र प्रातिपदिकस्य पारिभाषिकं विवरणम् एवमस्ति। तर्हि अत्र एवं तस्य स्वरूपमस्ति। एतद् वयं जानीमः इदानीम् अर्थवत् अधातुरप्रत्यय प्रातिपदिकमिति। परन्तु कुत्रचित् यदा विशेषसन्दर्भेषु तत्र प्रातिपदिकसंज्ञा भवति इति तस्य अनन्तरसूत्रे अस्ति। कारणम् अत्र एतद् वाक्यं भवन्तः पश्यन्तु, रामः सुप्रत्ययान्तः शब्दः प्रातिपदिकसंज्ञकः नास्ति। यदा प्रत्ययान्तत्वं भवति तर्हि प्रातिपदिकसंज्ञा न भवति। परन्तु कृदन्तशब्दानां तद्धितान्तशब्दानां प्रातिपदिकसंज्ञा अस्ति। तदर्थमेव अत्र अग्रिमम् एकं सूत्रं पाणिनिना कृतं। तत्र त्रिषु स्थानेषु विशेषविधिः अस्ति। कुत्र कृत् तद्धित समासाः इति। अर्थात् कृत् प्रत्ययान्त शब्दानां पूर्वं किमुक्तं, प्रत्ययान्त शब्दानां प्रातिपदिकसंज्ञा नास्ति इति उक्तं। परन्तु तत्र अपवादविधिः अस्ति। कृत् प्रत्ययानां तद्धित प्रत्ययान्त शब्दानां च एवं सामासिक शब्दानां, तत्रापि प्रत्ययः भवति, प्रत्ययः समासप्रत्ययः इति न भवति, परन्तु यदा द्वयोः पदयोः मेलनं भवति खलु समासः इत्युक्ते द्वयोः पदयोः मेलनं भवति। तर्हि तत्र द्वयोः पदयोः मेलनेन समासः भवति। तर्हि तत्रापि विभक्तयः भवन्ति, तेषां विभक्तीनां लोपः भवति इति अस्ति। परन्तु ते अपि प्रत्ययान्तशब्दाः। तस्मात् विशेषविधिः अस्ति। कृत् प्रत्ययान्तशब्दानां तद्धितप्रत्ययान्तशब्दानां तथा सामासिकशब्दानां प्रातिपदिकम् इति संज्ञा भवति इति। तर्हि प्रातिपदिकम् इति कुत्र अस्ति शास्त्रे इति अत्र मम विवरणस्य उद्देशः। तर्हि द्विधा प्रातिपदिकविधिः भवति। प्रातिपदिकम् इति पारिभाषिकः शब्दः। अयं पारिभाषिकसंज्ञा सूत्रद्वये अस्ति। सूत्रद्वयेन अर्थवदधातुरप्रत्ययप्रातिपदिकम् इति एकं सूत्रं, तदनन्तरं कृत्तद्धितसमासाश्च इति द्वितीयं सूत्रं। तर्हि प्रातिपदिकं किम् इति अवगन्तव्यं। प्रातिपदिकं किम् अवगम्यते, प्रातिपदिकार्थः कः इति अवगन्तुं शक्यते। अन्यथा प्रातिपदिकं वयं न जानीमः तर्हि प्रातिपदिकार्थम् इति कथ्यते चेत् केवलं तद् रटनमात्रं भवति इति कृत्वा एतस्य विवरणं कृतवान्। तर्हि प्रातिपदिकार्थः इति तत्र उक्तः। प्रातिपदिकार्थः इत्यस्य तत्र इदानीं प्रातिपदिकम् इति शब्दस्य विवरणं भवन्तः ज्ञातवन्तः। अर्थवदधातुरप्रत्ययप्रातिपदिकम् इति पारिभाषिकं विवरणं, तदनन्तरं कृत्तद्धितसमासाश्च इति। तत्रापि सूत्रद्वयोरपि तत्र प्रथमसूत्रे किमस्ति, तत्रापि शब्दाः द्विधा भवन्ति। व्युत्पन्नाः शब्दाः, अनन्तरं व्युत्पन्नशब्दाः अपि भवन्ति, अव्युत्पन्नशब्दाः अपि भवन्ति। तदपि भवन्तः जानन्तु। किञ्चित् एकनिमेषेण प्रतिपादयामि के शब्दाः भवन्ति। व्युत्पन्नाः शब्दाः इति अस्ति, पुनः अव्युत्पन्नाः शब्दाः इत्यपि सन्ति। कदाचित् भवन्तः जानीयुः। व्युत्पन्नाः इत्युक्ते यदा प्रकृति भवति पाणिनीय सूत्रानुसारं यदा कृतन्तशब्दाः तद्धितान्तशब्दाः एते सर्वे, यदा रमधातोः तत्र रामः इति शब्दः निष्पद्यते, अथवा दशरथस्य अपत्यं पुमान् इत्यर्थे दाशरथिः इति शब्दः, पर्वतस्य अपत्यं स्त्री इति पार्वती इति भवति, कृ धातोः तव्यप्रत्ययान्तः कर्तव्यम् इति शब्दः भवति। एतत् सर्वं मूलप्रकृतिः अस्ति। एते सर्वे व्युत्पन्नाः इत्युक्ते पाणिनीय सूत्राणाम् आधारेण, प्रत्ययानाम् आधारेण ये शब्दाः व्युत्पन्नाः निष्पन्नाः भवन्ति, तेषां प्रातिपदिकानां व्युत्पन्नप्रातिपदिकम् इति वयं वदामः। व्युत्पन्नप्रातिपदिकम् इति। परन्तु केचन शब्दाः अव्युत्पन्नाः अपि भवन्ति। कानिचन प्रातिपदिकानि अव्युत्पन्नानि भवन्ति। तत्र भवन्तः जानन्ति उणादिसूत्राणि इति सन्ति। उणादिसूत्राणि इति महर्षेः शाकटायनस्य सूत्राणि इत्युच्यन्ते। तत्र
तैः सूत्रैः अपि केचन शब्दाः निष्पन्नाः सन्ति इति अस्ति। तत्र गुणादिप्रकरणम् इति एकः विषयः लघु वैयाकरणसिद्धान्तकौमुद्याम् अस्ति। पाणिनेः सूत्राणि इति केचन कथयन्ति, केचन शाकटायनस्य सूत्राणि सन्ति इति केचन कथयन्ति। तर्हि तत्र तैः सूत्रैः ये शब्दाः यानि प्रातिपदिकानि निष्पन्नानि भवन्ति तानि अव्युत्पन्नानि इत्युच्यन्ते। अव्युत्पन्ने रामशब्दः उभयदापि कर्तुं शक्यते। रामशब्दस्य रमधातोः निष्पन्नः शब्दः इत्यपि भवति, अन्यथा राम इति अव्युत्पन्न इत्यपि वयं तद् विवक्षा यस्यास्य। तत्र इवं द्विधा शब्दाः द्विधान् प्रातिपदिकानि भवन्ति, व्युत्पन्नप्रातिपदिकानि अव्युत्पन्नप्रातिपदिकानि। यदा अव्युत्पन्नप्रातिपदिकानां कृते मूलतः अर्थवदधातुरप्रत्ययप्रातिपदिकम् इति तेन सूत्रेण तत्र प्रातिपदिकसंज्ञा भवति। यत्र व्युत्पन्नप्रातिपदिकानि भवन्ति कृदन्तशब्दाः अथवा कृदन्तप्रातिपदिकानि अथवा तद्धितान्तशब्दाः, तेषां तु ते व्युत्पन्नानि प्रातिपदिकानि तानि भवन्ति इति। यथा द्विधा प्रातिपदिकानि भवन्ति, व्युत्पन्नानि अव्युत्पन्नानि इति। एतदपि अस्मिन् सन्दर्भे अस्माभिः ईषद्मात्रं मनसि स्थापनीयमस्ति। तर्हि वयम् अग्रे गच्छामः। इदानीं प्रातिपदिकार्थमात्रे इति उक्तं। तर्हि प्रातिपदिकार्थमात्रे इत्यस्मिन् शब्दे प्रातिपदिकं नाम किम् इति वयम् इदानीं ज्ञातवन्तः। प्रातिपदिकस्य लक्षणमपि वयं दृष्टवन्तः, तस्य पारिभाषिकविवरणमपि वयं दृष्टवन्तः। इदानीं तत्र प्रातिपदिकार्थमात्रे इति तस्य विवरणं क्रियते। नियतोपस्थितिकः प्रातिपदिकार्थः इति भवतां ग्रन्थे प्रथमं यथा वृत्ति अस्ति, वृत्तिं वयं दृष्ट्वा गच्छामः। नियतेति नियता उपस्थितिः यस्य इति नियतोपस्थितिः इति विग्रहवाक्यं। नियता उपस्थितिः किं नाम नियता उपस्थितिः इति विषयः। नियता उपस्थितिः नियतोपस्थितिः इति उक्तं। तर्हि तत्र नियत उपस्थितिः नाम किमस्ति? नियमेन उपस्थितिः। नियमेन उपस्थितिः नाम किमस्ति इतोपि वदामः। यदा यस्मिन् प्रातिपदिके उच्चारिते यस्य अर्थस्य नियमेन उपस्थितिः भवति, अन्यत् न भवति, तदेव भवति। अर्थात् वयम् एकस्य प्रातिपदिकस्य उच्चारणं कुर्मः, तस्यैव अर्थबोधः भवति। अर्थात् कश्चन विशेषार्थः तत्र अस्ति, तस्यैव तत्र अर्थः भवति, उपस्थितिः भवति मनसि इति। यदा यः श्रोता भवति, यः वक्ता भवति, सः यस्य प्रातिपदिकस्य उच्चारणं भवति तस्मात् प्रातिपदिकात् यस्य अर्थस्य बोधः भवति, तत्र तस्य किं भवति? तस्य नियमेन उपस्थितिः भवति, सः तदर्थः इति। तदर्थः इति नाम प्रातिपदिकार्थः इति। यस्मिन् प्रातिपदिके उच्चारिते यस्य अर्थस्य नियमेन उपस्थितिः सः तदर्थः इति प्रातिपदिकार्थः इत्यर्थः। तत्र एवमस्ति, अहं वदामि तत्र पुनः प्रवृत्तिनिमित्तम् इति वयं वदामः। प्रवृत्तिनिमित्तं तथा व्यक्तिः च प्रातिपदिकार्थः इत्युच्यते। तत्र किञ्चित् वयम् अग्रे गच्छामः। प्रवृत्तिनिमित्तम् इत्युच्यते। प्रवृत्तिनिमित्तं व्यक्तिश्च प्रातिपदिकार्थः इति किञ्चित् विवरणं पश्यामः वयं। तत्र एकक्षणं पश्यतु। अत्र किञ्चित् एतेन विवरणं करिष्यामि अहम्। अत्र भवतां पुरतः इदानीम् एक स्लैड् दृश्यते, पश्यतु। प्रथमा विभक्ति गौः गोष्ठम् आगच्छति, उदाहरणद्वयं तत्र दत्तमस्ति। छात्रेण श्लोकः पठ्यते, एतत् सिद्धान्तकौमुद्यां नास्ति, किञ्चित् पृथक् अस्माभिः स्वीकृतमस्ति। तत्र पश्यतु, एतद् मया विवृतं। प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा नियतोपस्थितिकः प्रातिपदिकार्थः, मात्रशब्दस्य प्रत्येकं योगः, प्रातिपदिकार्थमात्रे लिङ्गमात्राद्याधिक्ये, तस्मिन् विषये अहं विवरणं करिष्यामि। प्रातिपदिकार्थमात्रे लिङ्गमात्राद्याधिक्ये
वचनमात्रे च परिमाणमात्रे इत्यपि अस्ति, तद् अत्र दत्तं नास्ति, तद् अहं विशेषतया तस्य विवरणं करिष्यामि। पश्यतु, तत्र एवमस्ति, प्रातिपदिकार्थः नाम यदा बालमनोरमायां वयं दृष्टवन्तः, यस्य उच्चारणेन अथवा किमपि यस्मिन् प्रातिपदिके उच्चारिते यस्य अर्थस्य नियमेन उपस्थितिः भवति, सः तदर्थः प्रातिपदिकार्थः इति। पश्यतु, प्रातिपदिकार्थस्य किञ्चित् सामान्यं विवरणम् अस्ति, द्विधा भवति। प्रवृत्तिनिमित्तम् अनन्तरं व्यक्तिः च प्रातिपदिकार्थः इति अस्ति। तत्र पश्यतु, यदा उदाहरणाय यदा वयं वदामः वृक्षः, वृक्ष इति प्रातिपदिकस्य उच्चारणं वयं कुर्मः, वृक्ष, तर्हि वृक्षत्वविशिष्टः वृक्षः इत्यर्थः। वृक्षः इत्युक्ते तत्र काचन जाति वर्तते, तर्हि वृक्षत्वम् इति भवति। तर्हि वृक्षत्वविशिष्टः इति तदेव शास्त्रीयविवरणपद्धतिः अस्ति एषा। तत्र वृक्ष इति प्रातिपदिकस्य वृक्षत्वविशिष्टः वृक्षः इत्यर्थः। अत्र वृक्षशब्दस्य वृक्ष इति प्रातिपदिकस्य प्रवृत्तिनिमित्तम्, अर्थात् तस्य शब्दस्य प्रवृत्ति कदा भवति, प्रवृत्तिनिमित्तं किमस्ति, वृक्षत्वमस्ति। वृक्षत्वं बोधयितुं वृक्ष इति शब्दः, वृक्ष इति प्रातिपदिकं। तस्मात् यदा वृक्ष इति प्रातिपदिकस्य प्रवृत्तिनिमित्तं नाम वृक्षत्वं, यदा वयं गौः इति वदामः, गौः इति वदामः चेत् गोत्वं तस्य प्रवृत्तिनिमित्तं। यदा गौ अस्ति इति कृत्वा गोत्वम् अस्ति इति कृत्वा गौः इति प्रयुज्यते, यदा अन्यथा तत्र गौ इति प्रयोक्तुं वयं न शक्नुमः। मनुष्यः इति शब्दः इति मनुष्य इति प्रातिपदिकं। मनुष्य इत्यस्य का अर्थः, मनुष्यत्वविशिष्टः मनुष्यः इत्यर्थः, गोत्वविशिष्ट गौ इत्यर्थः। एवं एतत् प्रवृत्तिनिमित्तं भवति, अर्थात् तस्य जातिः प्रवृत्तिनिमित्तं नाम एकया दृष्ट्या जातिः अस्ति, तत् एकया किं प्रवृत्तिनिमित्तं भवति। यदा उदाहरणाय भवन्तः अत्र पश्यन्तु, गौः गोष्ठम् आगच्छति इति एकं वाक्यं, गौः गोष्ठम् आगच्छति। गौः गोष्ठम् आगच्छति इत्यत्र किं भवति, गोष्ठम् इति कर्म भवति, अनन्तरं तत्र आगच्छति इत्यत्र वस्तुतः कर्तरिप्रयोगः, तस्मादेव तत्र कर्ता इति उक्तमस्ति, कर्तरिप्रयोगः अस्ति। तर्हि तस्मात् अत्र गो इति प्रातिपदिकस्य अर्थः गोत्वविशिष्ट गौः इत्यर्थः। एतत् शास्त्रीयं पारिभाषिकं विवरणमस्ति, गोत्वविशिष्ट गौः इति। इत्युक्ते तत्र प्रवृत्तिनिमित्तं गोत्वं, गोत्वं प्रवृत्तिनिमित्तम् अस्ति। तर्हि प्रातिपदिकार्थस्य अत्र गोशब्दात् तस्मात् प्रथमा भवति, कारणं तत्र प्रवृत्तिनिमित्तं प्रातिपदिकार्थः, प्रातिपदिकार्थं दर्शयितुं प्रथमा विभक्ति इति अस्ति। अर्थात् प्रातिपदिकार्थ मात्रे प्रथमा इति अस्ति, प्रातिपदिकार्थं दर्शयितुम् अयं एतस्य प्रातिपदिक केवलं प्रातिपदिकार्थं दर्शयितुं प्रथमा इति, तस्मात् गोशब्दात् अत्र प्रथमा भवति। तत्र पश्यतु, एतदपि किञ्चित् भवन्तः जानन्ति, अयमेकः प्रयोगः, कर्मणि प्रयोगः। छात्रेण श्लोकः पठ्यते इति अत्र प्रयोगः अस्ति, कर्मणि प्रयोगः अस्ति। अत्रापि एकः प्रथमा अस्ति। अत्र पश्यतु, छात्रेण इति कर्ता, पठ्यते इति कर्म। किमर्थं, कर्मणि प्रयोगः। कर्मणि प्रयोगे तत्र क्रियापदं कर्मणि प्रयुक्तः, क्रियाप्रत्ययः कर्मणि प्रयुक्तः अस्ति, तेन कारणेन पठ्यते इति कर्म। तर्हि पश्यतु, कर्म तत्र अभिहितमस्ति इति कृत्वा तस्मिन् विषये अहं यदा अभिहितम् अनभिहितम् इत्यादि विषये वयं प्रथमा प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इति सूत्रोत्तरं वयं तस्मिन् विषये चर्चां कुर्मः। केवलम् अत्र केवलम् उपरि वयं गच्छामः। पठ्यते इति कर्मणि प्रयोगः, तस्मात् पठ्यते इति क्रियापदमस्ति, तत् कर्म भवति, तस्मिन् विषये किञ्चित् अधिकविवरणं करिष्यामि अहं। छात्रेण श्लोकः पठ्यते इत्यत्र किं भवति, तत्र अत्र श्लोक इति प्रातिपदिकस्य अर्थः किं भवति, श्लोकत्वविशिष्ट श्लोकः इति, अर्थात् प्रवृत्तिनिमित्तं श्लोकत्वं। श्लोक इति प्रातिपदिकस्य उच्चारणे प्रवृत्तिनिमित्तं श्लोकत्वम्, अतः श्लोकः इति प्रथमा भवति इति उक्तं। तत्र छात्रेण श्लोकः पठ्यते इति अहं पश्यामि, एतावत् पर्याप्तम्। अत्र
एतावत् इतः पर्याप्तम्। इदानीं वयं पुनः तत्रैव गच्छामः। अस्माकं कुत्र एतस्मिन् गच्छामः। तर्हि पश्यतु, नियतोपस्थितिकः प्रातिपदिकार्थः इति विवरणं सामान्यतः अत्र समाप्तम्। अहं प्रातिपदिकं नाम किम् इति प्रतिपादितवान्। प्रातिपदिक संज्ञाविधायकानां सूत्राणां विषये प्रतिपादितवान्। अर्थवदधातुरप्रत्यय प्रातिपदिकम्, अनन्तरं कृत्तद्धितसमासश्च इति। तदनन्तरं प्रातिपदिकार्थः इत्यस्य पारिभाषिकं विवरणं नियतोपस्थितिकः प्रातिपदिकार्थः इति उक्तम्। नियतोपस्थिति नाम किं? नियता उपस्थिति इति उक्तं। नियता उपस्थिति इत्युक्ते नियमेन उपस्थिति इति तत्र उक्तं। नियमेन उपस्थिति नाम यस्मिन् प्रातिपदिके उच्चारिते यस्य अर्थस्य नियमेन उपस्थितिः भवति तस्य सः तदर्थः अथवा प्रातिपदिकार्थः इति उक्तं। तर्हि एतावदेकस्य वाक्यस्य विवरणम् इदानीम् अहं पश्यामि। सामान्यतः भवद्भिः ज्ञातं स्यात् नियतोपस्थितिकः प्रातिपदिकार्थः इति। तत्र पुनः आचार्यः कथयति मात्रशब्दस्य प्रत्येकं योगः। एतस्मिन् विषये अहं विवरणं कृतवान्। कारणम् अत्र ये शब्दाः भवन्ति तत्र द्वन्द्वसमासे तत्र द्वन्द्वान्ते यः शब्दः भवति, श्रूयमाणः शब्दः प्रत्येकम् अभिसम्बध्यते इति। तदेव मात्रशब्दस्य प्रत्येकं योगः इति तत्र उक्तं। प्रातिपदिकार्थं च लिङ्गं च परिमाणं च वचनं चेति द्वन्द्वः इति तत्र उक्तं। द्वन्द्वसमासः अस्ति। प्रातिपदिकार्थं च लिङ्गं च परिमाणं च वचनं चेति। तत्र प्रातिपदिकार्थलिङ्गपरिमाणवचनानि एव प्रातिपदिकार्थलिङ्गपरिमाणमात्रम् इत्यस्य इति अस्वपदविग्रहः इति उक्तं। तत्र प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रम् इति कारण मात्रम् इति तत्र विशेषयोगः अस्ति, विशिष्टमस्ति। तेन कारणेन तद् अस्वपदविग्रहः इति तत्र उक्तम्। मात्रशब्दः कस्मिन् अर्थे भवति? मात्रशब्दः अवधारणार्थे भवति। अवधारणं नाम तावदेव, ततोपि अधिकं न इति अवधारणं। यदा वयं तर्कसङ्ग्रहं पठामः चेत् पृथिव्यप्तेजो वायु आकाश काल दिक् आत्ममनांसि नवद्रव्याणि एव इति वयं वदामः। एव इति दशम इति तु नास्ति एव, तावदेव अस्ति इति अवधारणं करोति। तदेव मात्रशब्दः अत्र कस्मिन् अर्थे प्रयुक्तः? अवधारणार्थे प्रयुक्तः। अवधारणं नाम ततोपि अधिकं न, तावदेव तावन्मात्रमेव इत्यर्थे तस्य प्रयोगः भवति। तदेव अमरकोशे मात्रशब्दस्य मात्रं कार्स्ने अवधारणे इत्यमरः अमरकोशे अस्ति। पूर्ण कार्स्न्यं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः इति वयं पठितवन्तः। स्मरति खलु? अज्ञानतिमिरान्धस्य यदा तत्र तादृश श्लोकेषु तत्र दृश्य कार्स्न्यम् इति पूर्णम् इत्यर्थः। मात्रम् इति शब्दस्य पूर्णम्, अनन्तरम् अवधारणे इत्यमरः नित्यसमासः अस्ति। तत्र मात्रशब्दस्य तत्र वैशिष्ट्यं नाम, तत्र पश्यतु, मात्रशब्दस्य द्वन्द्वान्ते श्रूयमाणत्वात् इति। अयं द्वन्द्वसमासः। द्वन्द्वसमासस्य अन्ते मात्रशब्दः इति कृत्वा तस्मिन् द्वन्द्वसमासे यानि पदानि सन्ति तेभ्यः पदेभ्यः सह मात्रशब्दस्य योगः भवति, अन्वयः भवति चेत् किं भवति? तेन प्रातिपदिकार्थे लिङ्गे परिमाणे वचने च प्रत्येकम् अन्वयः इत्यर्थः। पश्यतु, एतद् महत्त्वपूर्णं वाक्यं किमस्ति? मात्रशब्दस्य द्वन्द्वान्ते श्रूयमाणत्वाद् प्रातिपदिकार्थे लिङ्गे परिमाणे वचने च इति तत्र एवं प्रत्येकम् अन्वयः इति भवति चेत् किं भवति? प्रातिपदिकार्थमात्रे, लिङ्गमात्रे, परिमाणमात्रे,
वचनमात्रे च प्रत्येकम् अन्वयः इति तत्र तत्र प्रत्येकम् अन्वयः भवति। एकैकेन शब्देन सह तत्र किं भवति, तस्य शब्दस्य योगः भवति। कस्य शब्दस्य योगः भवति? मात्रशब्दस्य योगः भवति। प्रातिपदिकार्थमात्रे, लिङ्गमात्रे, वचनमात्रे, परिमाणमात्रे इति तत्र अन्वयः भवति। एतत् महत्वपूर्णविषयः अस्ति। अग्रे वयं गच्छामः। तर्हि इदानीं प्रातिपदिकार्थमात्रे इति भवन्तः ज्ञातवन्तः। प्रातिपदिकार्थमात्रे इत्यस्य विवरणं कृतं मया। प्रातिपदिकार्थमात्रे इति उक्त्वा तदनन्तरं द्वितीयः शब्दः तत्र विवरणे अस्ति। वयं पश्यामः तत्र प्रातिपदिकार्थमात्रे इति प्रातिपदिकार्थं दर्शयितुं, प्रातिपदिकार्थं बोधयितुं प्रथमा विभक्ति। प्रातिपदिकार्थः नाम किम् एतत् सर्वम् अस्माभिः इदानीं लक्षितं पठितं च। इदानीं द्वितीयः शब्दः अस्ति अत्र लिङ्गमात्राद्याधिक्ये इति कश्चन प्रयोगः अस्ति। तत्र एकैकस्य शब्दस्य उच्चारणेन तत्र किम् अवगन्तुं शक्नुमः वयं? यदा कृष्णः इति उच्चार्यते, कृष्णः इति यदा उच्चार्यते तत्र कृष्णत्वं, तस्य देवकीपुत्रः कृष्णः, देवकीपुत्रः कृष्णः इति बोधः जायते। तत्तु अस्ति एव। तेन सह तस्य पुंस्त्वमपि वयम् अवगन्तुं शक्नुमः। यदा बालः इति उच्यते, बालः इति उच्यते, तत्र कस्यचित् बालत्वं, बालत्वविशिष्टः बालः इति, बालत्वविशिष्टः बालः इति प्रवृत्तिनिमित्तं वयम् अवगच्छामः, प्रवृत्तिनिमित्तं वयम् अवगच्छामः। रैट्? तत्र प्रातिपदिकार्थः इति यस्मिन् उच्चारिते इति वयं पुनः स्मरामः। बालः इति अयं माणवकः इत्यर्थः भवति। तेन सह तस्य पुंस्त्वमपि वयम् अवगन्तुं शक्नुमः, पुल्लिङ्गत्वमपि वयम् अवगन्तुं शक्नुमः। तर्हि तद् किमस्ति? लिङ्गमात्र आधिक्ये इति तदुच्यते। अर्थात् लिङ्गमात्रम् इति केवलं वक्तुं न शक्नुमः। श्रीः इति वयम् उच्चारणं कुर्मः। श्रीः इति वयम् उच्चारणं कुर्मः चेत् तत्र श्री इति प्रातिपदिकस्य अर्थः भवति लक्ष्मी। श्रीः नाम लक्ष्मी। लक्ष्मी इति लक्ष्मीदेवी अस्ति, तस्याः अवगमनं, तदर्थस्य अवगमनं भवति। तेन सह स्त्रीत्वस्यापि अवगमनं भवति, स्त्रीलिङ्गस्यापि अवगमनं भवति। तदेव लिङ्गमात्राद्याधिक्ये इति भवति। तत्र प्रातिपदिकार्थमात्रे प्रथमा इति एतदुक्तं, परन्तु प्रातिपदिकार्थे लिङ्गमपि भवति, लिङ्गमपि भवति, परन्तु तत्र लिङ्गमात्राद्याधिक्ये इति किमर्थम् उक्तम् इत्युक्ते तत्र विशेषतया केवललिङ्गस्य अवगमनं तु न भवति, प्रातिपदिकार्थेन सहैव लिङ्गस्य अवगमनं भवति। तस्मिन् विषये वयं किञ्चित् अस्माभिः किञ्चित् विवरणं करणीयमस्ति। तत्र अग्रे तस्य विवरणं भवति यदा लिङ्गानां विषये तत्र तत्र किञ्चित् एतद् भवति। तत्र शब्दानां लिङ्गविषये किञ्चित् प्रतिपादयामि। तत्र त्रिप्रकारकाः भवन्ति। तत्र अहं दर्शयामि, तत् अग्रेपि वयं पठामः। तत्र नियतलिङ्गाः शब्दाः इति केचन, नियतलिङ्गाः शब्दाः इति, पुनः केचन सन्ति अनियतलिङ्गाः इति, अनियतलिङ्गाः इति केचन शब्दाः। तदनन्तरं पुनः कः आलिङ्ग इति केचन शब्दाः भवन्ति। एवं किं किम् अस्ति? नियत, अनियत, अनन्तरम् अलिङ्ग इति। नियतलिङ्ग, अनियतलिङ्ग, अलिङ्ग इति तत्र त्रिधा लिङ्गानां भेदः अस्ति शब्देषु। तद् अस्माकम् अत्र दत्तमस्ति, भवन्तः द्रष्टुं शक्नुवन्ति। पश्यतु, अलिङ्गाः नियतलिङ्गाश्च प्रातिपदिकार्थमात्रे इत्यस्य उदाहरणम् इति अस्ति। तत्र एते शब्दाः कीदृशाः? अलिङ्गाः इति शब्दाः। तदनन्तरं पुनः नियतलिङ्गाः इति। अलिङ्गाः के भवन्ति? अलिङ्गाः इति येषां विशेषतया लिङ्गं नास्ति अथवा सर्वलिङ्गेषु समानं भवति तादृशशब्दाः। ते के सन्ति?
यदा अव्ययः इत्युच्यते अव्ययशब्दाः वयं यदा वयं वदामः सदृशं त्रिषु लिङ्गेषु सर्वासु च विभक्तिषु वचनेषु च सर्वेषु यद् न वेदि तदव्ययम् इति अस्ति। अर्थात् तस्य वैशिष्ट्यं नाम तेषां शब्दानां वैशिष्ट्यं नाम तेषु शब्देषु कदापि तत्र लिङ्गभेदः न भवति। समानलिङ्गे एव समानमेव लिङ्गमेव नास्ति अलिङ्गम् इत्युच्यते अथवा सर्वत्र समानं भवति। यदा उदाहरणाय उच्चैः नीचैः इत्यादि शब्दाः अत्र उदाहरणरूपेण दत्ताः सन्ति। अन्यानि अपि अव्ययानि वयं तत्र स्वीकर्तुं शक्नुमः। अन्यानि अपि अव्ययानि एतस्य उदाहरणानि। तेषां किमस्ति अलिङ्गाः इत्युक्ते पूर्णरूपेण तत्र लिङ्गं नास्ति इति नास्ति। तत्र किं भवति तत्र किं यदा तत्र प्रत्ययाः भवन्ति तेषां प्रत्ययानां तत्र लोपः भवति। लोपः भवति इति कृत्वा तत्र प्रातिपदिकार्थमेव तत्र भवति। विशेषतया तत्र लिङ्गव्यवस्था नास्ति। तेन अव्ययादाप्सुपः इति तत्र सूत्रमस्ति। अव्ययादाप्सुपः इति अव्ययप्रकरणम् इति अस्ति वैयाकरणसिद्धान्तकौमुद्याम्। अव्ययप्रकरणम् इति तत्र अव्ययादाप्सुपः इति तत्र द्रष्टुं शक्यते। तत्र लोपः भवति प्रत्ययानां विभक्तिप्रत्ययानामपि तत्र लोपः भवति बहुशः। तर्हि तत्र तादृशाः शब्दाः भवन्ति तत्र विशेषलिङ्गस्य अनुपस्थितिः भवति। अव्यये कस्यापि लिङ्गस्य अनुपस्थितिरिति तदपि प्रातिपदिकार्थमात्रमेव ततः भवति। यदा उच्चैः इत्युक्ते तत्र कस्मिन् लिङ्गे इति लिङ्गबोधः इत्युक्ते तत्र लिङ्गार्थः तु तत्र नास्ति। उच्चैः नीचैः इति उदाहरणद्वयं दत्तम्। द्वितीयः शब्दः अस्ति द्वितीयप्रकारः अस्ति नियतलिङ्गाः इति। नियतलिङ्गाः शब्दाः भवन्ति। अर्थात् अस्य शब्दस्य उच्चारणं किमस्ति अस्मिन्नेव लिङ्गे तस्य प्रयोगः भवति। यदा उदाहरणाय कृष्णः इति शब्दः। कृष्णशब्दे पुंस्त्वस्य श्रीशब्दे स्त्रीत्वस्य ज्ञानशब्दे नपुंसकत्वस्य च नियमेन भानमस्ति। किमर्थं तेषां नियतलिङ्गत्वात् ते शब्दाः तेषां लिङ्गं निश्चितमस्ति। ते नियतलिङ्गाः शब्दाः। अर्थात् कृष्णः इति पुल्लिङ्गे एव प्रयोगः भवति। कृष्णः इति तस्मिन् अर्थे तद्वदामि। कृष्णा इत्यपि स्त्रीलिङ्गे प्रयोगः अस्ति परन्तु तत्र प्रवृत्तिनिमित्तं भिन्नं भवति। कृष्णः इत्यत्र देवकीनन्दनः कृष्णः इति प्रवृत्तिनिमित्तं। कृष्णा इति वयं वदामः तत्र प्रवृत्तिनिमित्तं भिन्नमस्ति। तत्र कृष्णा इत्युक्ते द्रुपदकन्या कृष्णा पाञ्चाली इत्यर्थः भवति कृष्णा इत्युक्ते। तर्हि प्रवृत्तिनिमित्तं भिन्नं जातं। तत्र समानप्रवृत्तिनिमित्तं त्रिषु लिङ्गेषु भवति तर्हि तदा लिङ्गं भवति अथवा नियतलिङ्गं भवति। अलिङ्गमिति नास्ति एव तत्र लिङ्गं नास्ति। नियतलिङ्गं नाम तस्मिन् प्रवृत्तिनिमित्ते तदेव लिङ्गं भवति अन्यत् न भवति इति नियतलिङ्गत्वम् इति। देवकीनन्दनः कृष्णः। देवकीनन्दनः इत्यर्थे कृष्णः इति पुल्लिङ्गे एव भवति। तत्र भेदः नास्ति। तत्र तस्मिन् अर्थे एकैकस्य शब्दस्य तस्मादेव यदि पर्यायशब्दाः भवन्ति चेदपि तत्र पर्यायशब्दानामपि प्रवृत्तिनिमित्तं भवति। प्रवृत्तिनिमित्ताधारेणैव तस्य लिङ्गानां प्रयोगः भवति। यदा एवमस्ति यदा वयं जानीमः दाराः इति प्रयोगः अस्ति। दाराः इति पुल्लिङ्गे प्रयुज्यते। दाराः इत्युक्ते पत्नी इत्यर्थः परन्तु तत्र प्रवृत्तिनिमित्तम् आधारीकृत्य दाराः इति वदन्ति। तर्हि एकैकस्य शब्दस्य सूक्ष्मदृष्ट्या वयं पश्यामः तत्र एकैक प्रवृत्तिनिमित्तं भवति। तद् आधारेण प्रवृत्तिनिमित्तम् इति जाति। प्रवृत्तिनिमित्त आधारेण तत्र किं भवति शब्दः प्रातिपदिकार्थः भवति। नियतलिङ्गाः इत्युक्ते किं भवति एकस्य शब्दस्य कृष्णशब्दे पुंस्त्वस्य श्रीशब्दे स्त्रीत्वस्य ज्ञानशब्दे नपुंसकत्वस्य च नियमेन भानमस्ति। तेन कारणेन तत्र विशेषतया तत्र प्रातिपदिकार्थमात्रे इति पर्याप्तं। किमर्थं तत्र लिङ्गस्य तु नियत
संस्कृतमस्ति, तस्य विशेषतया बोधः नास्ति। तत् प्रातिपदिकार्थमात्रे इत्युच्चारणेनैव तदपि भवति। कारणं सः ते शब्दाः नियतलिङ्गाः इत्युक्ते तेषां लिङ्गं तु निर्धारितमस्ति, तत्र भेदः न भवति, नियतलिङ्गाः भवन्ति। परन्तु लिङ्गमात्राद्याधिक्ये इति विषयः यत्र भवति तत्र तु तृतीयप्रकारः मया पूर्वं सूचितः अनियतलिङ्गाः शब्दाः। तृतीयः प्रकारः अस्ति अनियतलिङ्गाः इत्युक्ते तस्य किं भवति, यदा वयं तत्र वयं वदामः यदा समासादिप्रकरणेषु एतादृशानां शब्दानां विवरणं भवति तत्र त्रिषु लिङ्गेषु अपि तत्र प्रवृत्तिः भवति। प्रवृत्तिनिमित्तम् एकं, प्रवृत्तिनिमित्तं तु एकमेव अस्ति, परन्तु त्रिषु लिङ्गेषु अपि प्रवृत्तिः भवति, त्रिषु लिङ्गेषु अपि तस्य प्रयोगः भवति। यदा तटः इति शब्दः समुद्रतीरम् इत्यर्थः, नदीतीरं वा समुद्रतीरं वा इत्यादि तत्र तत्र तस्य आशयः। तत्र एवमस्ति, तत्र पश्यतु, तटः इति प्रवृत्तिनिमित्तम् एकमस्ति। तटः इत्युक्तेपि समुद्रतीरं वा नदीतीरं वा तीरम् इत्यर्थः। तटी इत्युक्तेपि स एव अर्थः। भाषितपुंस्कम् इति वयं वक्तुं शक्नुमः एतेषां शब्दानां। तत्र एवमस्ति, त्रिषु लिङ्गेषु अपि तस्य प्रयोगः अस्ति। तटः, तटी, तटं प्रवृत्तिनिमित्तम् एकमेव, तटत्वं। तटत्वम् इत्येव तटत्वविशिष्टं विशिष्टः तटः, तटत्वविशिष्ट तटी, तटत्वविशिष्ट तटम् इति प्रवृत्तिनिमित्तं तु समानमेव अस्ति, परन्तु लिङ्गभेदः अस्ति। पुल्लिङ्गेपि प्रयोगः भवति, स्त्रीलिङ्गेपि प्रयोगः भवति, नपुंसकलिङ्गेपि प्रयोगः भवति। तादृशशब्दानां किं भवति, तादृशान् शब्दान् वयं किं वदामः, अनियतलिङ्गाः इति। ते शब्दाः अनियतलिङ्गाः भवन्ति। तादृश बहवः शब्दाः भवन्ति। तत्र तत्र भिन्न भिन्न अर्थे तस्य प्रयोगः, एकस्मिन्नेव अर्थे भिन्नलिङ्गेषु तस्य प्रयोगः भवति। तटः, तटी, तटम् इति तत्र अस्ति। तत्र विशेषः नाम प्रातिपदिकार्थस्य बोधः अपि भवति। तेन सह अत्र अस्मिन् सन्दर्भे अयं शब्दः स्त्रीलिङ्गे प्रयुक्तः अथवा नपुंसकलिङ्गे प्रयुक्तः अथवा तत्र किं वदामः, पुल्लिङ्गे प्रयुक्तः इति लिङ्गमात्र आधिक्यम् इति तत्र प्रथमा इति उक्तम्। अत्र प्रातिपदिकार्थं विहाय तत्र लिङ्गम् अपि, लिङ्गम् अत्र लिङ्गमपि तत्र किं भवति, अवगमनं भवति। किमर्थम् इत्युक्ते तत्र तस्य नियतलिङ्गत्वं नास्ति इति तस्य आशयः। पुनः द्वितीयं लिङ्गमात्राध्याधिक्ये इत्युक्ते चेत् लिङ्गं तु प्रातिपदिकार्थेन सह एव भवति, केवललिङ्गस्य प्रयोगः तु न भवति। प्रातिपदिकं विना लिङ्गस्य प्रयोगः तु न भवति। कारण पुल्लिङ्गं वा नपुंसकलिङ्गं वा स्त्रीलिङ्गं वा भवतु, तत् प्रातिपदिकार्थेन सह एव मिलति। स्वतन्त्ररूपेण लिङ्गस्य प्रतिपादनं कुत्रापि न भवति। तस्मात् लिङ्गमात्रे प्रथमा इति तु न सम्भवति एव। लिङ्गमात्रे प्रथमा इति प्रातिपदिकार्थे प्रथमा इति भवति, यदा वृक्षत्व विशिष्ट वृक्ष इति भवति। परन्तु लिङ्गमात्रे इत्यस्य कथं विवरणं कर्तुं वयं शक्नुमः? लिङ्गमात्रे प्रथमा इति तु न शक्यते, कारणं तस्य स्वतन्त्रप्रयोगः नास्ति। लिङ्गस्य स्वतन्त्रप्रयोगः नास्ति, केवलं लिङ्गम् इति कुत्रापि प्रयोगः नास्ति। अनन्तरं तत्र प्रातिपदिकार्थेन विना लिङ्गमात्रस्य कुत्रापि तत्र उपस्थितिः न भवति इति कृत्वा प्रातिपदिकार्थं ततोप्यधिकं, तदेव लिङ्गमात्राद्याधिक्ये ततोप्यधिकं तत्र लिङ्गं च यत्र प्रतिपादयति तत्र लिङ्गमात्राद्याधिक्ये इति प्रयोगः भवति। यदा विशेषतया अनियतलिङ्गस्थानेषु विशेषतः, कारणं तत्र तटः इत्युच्यते, प्रातिपदिकार्थः ज्ञातः, तेन सह लिङ्गस्यापि बोधः भवति तत्र। इदानीम् अस्मिन् सन्दर्भे
अयं शब्दः पुल्लिङ्गे प्रयुक्तः इति। तटी इति उक्तं। तटत्वविशिष्ट तट इति नियमेन तत्र तत्र निमित्तं प्रवृत्तिनिमित्तम् अभवत्, प्रातिपदिकार्थः ज्ञातः, परन्तु अयं शब्दः त्रिषु लिङ्गेषु, तर्हि तटी इत्युक्तं, तर्हि अयं स्त्रीत्वविशिष्टः शब्दः। तटम् इत्यत्र एवमेवं किं भवति, तत्रापि तटम् इत्यत्र कीदृशः शब्दः अस्ति, अयं नपुंसकलिङ्गशब्दः इति तत्र भवति अर्थः। एवं भिन्नभिन्नसन्दर्भेषु एवं त्रिधा तत्र शब्दानां लिङ्गव्यवस्था अस्ति। अलिङ्गाः शब्दाः, नियतलिङ्गाः शब्दाः, अनन्तरं पुनः अनियतलिङ्गाः शब्दाः इति। विशेषतया अनियतलिङ्गानामेव तत्र लिङ्गमात्राद्याधिक्ये इति भवति। अन्येषां शब्दानां तत्र नियतलिङ्गानां तु लिङ्गमात्राद्याधिक्ये इति वक्तव्यं नास्ति। तत् प्रातिपदिकार्थ उच्चारणेन सह लिङ्गस्यापि बोधः भवति। तस्मादेव तत्र एवं प्रश्नः अस्ति, प्रातिपदिकार्थे इत्युच्यते चेत्, प्रातिपदिकार्थमात्रे इत्युच्यते चेत् लिङ्गस्यापि बोधः जायते खलु, तर्हि पुनः किमर्थं लिङ्गमात्राद्याधिक्ये इति प्रयोगः अत्र इति एतस्य उत्तरम् इदानीं मया प्रतिपादितम्। अर्थात् प्रातिपदिकार्थमात्रे प्रातिपदिकस्य उच्चारणेन नियतलिङ्गानामेव लिङ्गबोधः भवति, तत् तेन सह भवति। परन्तु अनियतलिङ्गानां शब्दानां तथा न भवति। तदर्थं तत्र लिङ्गमात्राद्याधिक्ये इति प्रयोगः। तस्य उदाहरणं तटः, तटी, तटम् इति तत्र उदाहरणानि अपि तत्र दत्तानि सन्ति। तावदेव तत्र वक्तव्यमस्ति। तदनन्तरं पुनः वयम् अग्रे गच्छामः। परिमाणमात्रे इति एकः शब्दः अस्ति। परिमाणमात्रे इति एकं परिमाणमात्रे इति अस्ति। परिमाणमात्रे इत्युक्ते तत्र किमस्ति, परिमाण शब्दानां प्रयोगः यत्र भवति, यदा यदा सामान्यतः द्रव्यं भवति तस्य परिमाणं भवति। यदा वयं वदामः, यदा वयं 1 किलो शर्करा इति वदामः अथवा किमपि तादृशशब्दानां प्रयोगं कुर्मः, तर्हि परिमाण इति मापनं, तदर्थमस्ति यः शब्दः भवति मापनम् इत्यर्थः। तस्मिन् विषये परिमाणमात्राद्याधिक्ये, परिमाणमात्रे प्रथमः मापनं, प्रातिपदिकार्थेन सह तस्य मापनमपि तत्र दर्शयितुं तत्र प्रथमा विभक्ति भवति इति उक्तं। तत्र तस्य कृते अश्चन तत्र द्रोणः इति परिमाणवाचकः शब्दः दत्तः अस्ति। परिमाणवाचकः शब्दः तत्र एतत् सर्वम् इदानीं मया प्रतिपादितं, तत्सर्वं भवतां पुस्तके अस्ति, भवन्तः द्रष्टुं शक्नुवन्ति। अनन्तरं एतत् सर्वं तत्र लिङ्गानाम् अनियतोपस्थितिः एतत् सर्वं मया प्रतिपादितमस्ति, रैट्। तत्र पश्यतु, द्रोणः इति कश्चन परिमाणवाचकः शब्दः, तत्र कश्चन क्रमः अस्ति। किं द्रोणो नाम अत्र लिखितमस्ति, भवन्तः द्रष्टुं शक्नुवन्ति। जालसूर्यमरीचिस्थं त्रसरेणुरिति स्मृतं ते अष्टौ लिक्षातु तास्तिस्रो राजसर्षप उच्यते गौरस्तु ते त्रयषट्टे यवः अस्ति। पुनः किमस्ति, एकक्षणं, यवः मध्यं, यवो मध्यस्तु ते त्रयः कृष्णल पञ्चते माष ते सुवर्णस्तु षोडश फलं सुवर्णश्चत्वार पञ्चवापि प्रकीर्तितम् इति। फलद्वयं तु प्रसृतं द्विगुणकुडवं मदं चतुर्भिः कुडवै प्रस्थश्चत्वर आडकाः आडगैस्तैश्चतुर्भिस्तु द्रोण इत्यभिधीयते। वयं वदामः खलु 1 ml 100 ml इत्यादि इत्यादि। यदा 10 ml भवति, 100 ml भवति, एवं 1000 ml भवति चेत् 1 लिटर् भवति इत्यादि इत्यादि। तादृशम् अत्र पुरातनकालस्य कश्चन, यदा वयं 1 ग्राम् 10 ग्राम् 100 ग्राम् इदानीं 1000 ग्राम् इति वदति, 1 किलोग्राम् वदति, 1 टन् भवति इत्यादि इत्यादि। यदा इदानीम् आधुनिकपारिभाषिकशब्दाः तत्र सन्ति, तादृश पुरातनपारिभाषिकशब्दाः एते द्रोणशब्दः इति। द्रोणशब्दः इत्युक्ते तत्र किमस्ति,
तत्र एवमस्ति आठकं तत्र 4 आठकम् इति 4 आठकानि एकद्रोणः इति तत्र एवमस्ति स्टार्टिंग इति तत्र एवमस्ति जालसूर्यमरीचिस्तम् इति तत्र यदा वयं जानीमः तत्र अत्यन्त सूक्ष्म वेट् इति किमस्ति यदा वयं सूर्यप्रकाशः आगच्छति सूर्यस्य किरणानि भवन्ति यदा वयम् उपविश्य पश्यामः चेत् सूर्यकिरणस्य मध्ये कानिचन कणानि तत्र कणाः केचन कणाः तत्र दृश्यन्ते तत्र एवं लघु लघु कणः दृश्यते तदेव किं वदामः वयं तत्र तस्य नाम एव अस्ति जालसूर्यमरीचिस्तं त्रसरेणुरिति स्मृतम् इति जालसूर्यमरीचिस्तं जालः भवति यत्र यदा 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 वातायनादिकं भवति अथवा कुत्रचित् पुरातनगृहेषु चेत् उपरि किञ्चित् सुषिरादिकं भवति छिद्रमस्ति तर्हि ततः एवं मरीचि भवति मरीचि इति किरणमस्ति सूर्यस्य जालसूर्यमरीचिस्तम् इति तत्र जालसूर्यमरीचि मध्ये यत् सूक्ष्मरूपेण यः कणः दृश्यते सः कणः त्रसरेणुः इत्युच्यते तस्य नाम अस्ति त्रसरेणु इति उच्यते पुनः तदस्ति बेस् यूनिट् पुरातनकालस्य बेस् यूनिट् यदा तत्र प्रथम यदा इदानीन्तनकाले वयं 1 ग्राम् इत्यादिकं यद् वदामः तद् बेस् यूनिट् इति मिल्लिग्राम् इति वयं यद् वदामः तस्य तादृश पुरातनकालस्य अत्यन्त सूक्ष्म मापनमस्ति त्रसरेणु इति पुनः तदा 8 त्रसरेणु एकलिक्षा भवति त्रिलिक्षा एकराजसर्षभ भवति तदेकैकमापनस्य नाम एकराजसर्षभ भवति तदनन्तरं 6 राजसर्षभ एकगौर भवति 6 गौरम् एकं यवं 3 यवम् एकं मध्यम् अथवा कृष्णलमपि नाम अस्ति मध्यम् इत्यपि अस्ति कृष्णलम् इत्यपि अस्ति पश्यन्तु भवन्तः अत्र एतत् सर्वं तत्रमस्ति गौर 3 6 यवो मध्यस्तु 3 कृष्णल पञ्चते माषः कृष्णते पञ्चत तत्र किमस्ति कृष्णलम् एकम् 8 कृष्णल एकमाषं 16 माषम् एकसुवर्णं 4 अथवा 5 सुवर्णम् एकं फलं द्विफलम् एकं प्रसृतं द्विप्रसृतम् एकं कुडवं 4 कुडवम् एकप्रस्थं 4 प्रस्थम् एक आठकं 4 आठकम् एकद्रोणं द्विद्रोणं कुम्भं 16 द्रोणं शूर्पम् इति एवं क्रमः अस्ति चतुर्भिः कुडवैः प्रस्थाश्चत्वार आठकः आठकैश्चतुर्भिस्तु द्रोण इत्यभिधीयते कुम्भो द्रोणद्वयं शूर्प खारी द्रोणास्तु 16 इति एतद् पुरातनकालस्य एक मापनसम्प्रदायः मापनविवरणमस्ति तत्र एवमस्ति इदानीं वयं तत्र पश्यामः एषा एका पट्टिका अस्ति अर्थात् एवम् अत्र प्रथम परिमाणम् इत्यर्थं बोधयति तत्र एवमस्ति तत्र परिमाणे द्रोणः इति परिमाणे कथमस्ति द्रोणशब्दस्य यदा द्रोणः इति वयं वदामः तत्र भागद्वयमस्ति द्रोण इति वयं वदामः तत्र भागद्वयमस्ति द्रोण इति तत्र प्रातिपदिकं भवति प्रकृति भवति तदनन्तरं प्रथम एकवचनं सु इति प्रत्ययः भवति अत्र भागद्वयं द्रोण इति प्रकृति तदनन्तरं तत्र प्रत्ययः इति तत्र द्रोणम् इति तत्र प्रकृति अनन्तरं प्रत्ययः इति अस्ति तत्र एवं भवति प्रकृतेः द्रोणस्य प्रकृति अस्ति द्रोणः प्रकृति अर्थः द्रोणः इति अस्ति द्रोणत्व विशिष्ट द्रोणः इति तस्य सु इति प्रत्ययेन सह किं भवति परिमाणः इति सु अपि परिमाणः अस्ति तत्रापि एकत्वं दर्शयति तत्रापि परिमाणः अस्ति द्रोण इत्यत्रापि परिमाणमस्ति तत् प्रकृत्यर्थः अस्ति सु इत्यपि तत्र किं भवति परिमाण प्रत्ययार्थः परिमाणः अस्ति तत्र एतयोः द्वयोः
अभेदेन सम्बन्धः भवति। अर्थात् द्रोणत्वविशिष्ट द्रोणः इति अभेदसम्बन्धः भवति। अभेदः इति द्रोण इत्यस्य एकः अर्थः, सुप्रत्ययस्य अपरः अर्थः नास्ति। तर्हि प्रकृत्यर्थेन तत्र पश्यतु, तत्र एवमस्ति, भवन्तः टेक्स्ट् पश्यन्तु, अहं दर्शयामि। द्रोणरूपं यत् परिमाणं, तस्य अर्थः नाम द्रोणो व्रीहिः इत्यस्य कः अर्थः? द्रोणरूपं यत् परिमाणं तत् परिच्छिन्नः व्रीहिः इत्यर्थः। अर्थात् एकद्रोण परिमितं धान्यम् इत्यर्थः इति तस्य आशयः। तर्हि कथं तस्य व्रीहि इत्यनेन सह द्रोण इत्यस्य कथम् अन्वयः भवति, द्रोण इति कथं प्रातिपदिकार्थं दर्शयति, परिमाणार्थं दर्शयति इति अत्र विवरणम् अस्ति। तस्य विवरणस्य वयं तस्मिन् इदानीम् अद्यतन अस्माकं समयः अत्र सम्पूर्णः जातः इति कृत्वा वयम् एवं कुर्मः। एतस्य वाक्यस्य विवरणं, कस्य वाक्यस्य? परिमाणमात्रे द्रोणो व्रीहिः इत्यस्य विवरणं वयम् अग्रिमे वर्गे श्वः प्रातःकाले वयं कुर्मः। अन्यत् भवन्तः पठन्तु। वयं शान्तिमन्त्रेण धन्यवादः। धन्यवादः महोदय। शान्तिमन्त्रेण समाप्य। धन्यवादः महोदय। धन्यवाद महोदय। धन्यवादः। धन्यवादः। धन्यवाद महोदय। शान्तिमन्त्रेण धन्यवादः महोदय। धन्यवाद महोदय। सर्वे धन्यवाद महोदय।